श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमाधवीयस्तोत्रं पृथिर्उवाच। त्रिविक्रमाय मितविक्रमाय महावराहाय सुरोत्तमाय श्रीशार्ङ्गचक्रासिगदाधराय नमोऽस्तु ते देववर प्रसीद। तव देहात् जगज्जातं पुष्करद्वीपमुत्थितं ब्रह्माणमिह लोकानां भूतानां शाश्वतं विदुः। तव प्रसादात् देवोऽयं दिवं भुक्ते पुरन्दरः। तव क्रोधाद्विबलवान् जनार्दनजितो बलिः। दाता विधाता संहर्ता त्वयि सर्वं प्रतिष्ठितं। मनोकृतान्तोऽधिपतिर्ज्वलनः पवनोदनः। वर्णाश्रमधर्माश्च सागरास्तरवोचलाः। नद्यो धर्मश्च कामाञ्च यज्ञस्य च क्रियाः। विद्या वेद्यं च सत्त्वं च ह्नीः श्रीः कीर्तिधृतिः क्षमा। पुराणं वेद वेदाङ्गं साङ्ख्ययोगौ भवाभवौ। जङ्गमं स्थावरं चैव भविष्यं च भवच्छयत्। सर्वं तच्च त्रिलोकेषु प्रभावोपहितं तव। त्रिदशोदारफलदः स्वर्गश्रीचारुपल्लवः। सर्वलोकमनः कान्तः सर्वसत्त्वमनोहरः। विमानानेकविटपस्तो यदाम्बुमधुस्रुवः। दिव्यलोकमहास्कन्दः सत्यलोकप्रशाखवान्। सागराकारनिर्यासो रसातलजलाश्रयः। नागेन्द्रपादपापेतो जन्तुपक्षिनिषेवितः। शीलाचारार्य गन्धस्त्वं सर्वलोकमयोद्रुमः। द्वादशार्कमयद्वीपो रुद्रेकादशपत्तनः। वस्वष्टाचलसंयुक्तस्त्रैलोक्याभोमहोदधिः। सिद्धसाध्योर्मिकललिः सुपर्णानिलसेवितः। दैत्यलोकमहाग्रहो रक्षोरगजशाकुलः। पितामहमहाधैर्यः स्वर्गश्रीरत्नभूषितः। दीदीश्रीकान्तिभिर्नित्यं नदीभिरुपशोभितः। कालयोगमहापर्व प्रयागगतिवेगवान्। त्वं सयोगमहावीर्यो नारायणमहार्णवः। कालो भूत्वा प्रसन्नाविर्हादयसे पुनः। त्वया सृष्टाश्रयो लोकास्य त्वमेव प्रतिसंहताः। विशन्ति योगिनः सर्वे त्वामेव प्रतियोजिताः। युगे युगे युगान्ताग्रिः कालमेधो युगे युगे मम भारावताराय देवं त्वं हि युगे युगे। त्वं हि शुक्लः कृतयोगे त्रेतायां चम्पकप्रभः। द्वापरे रक्तसङ्काशः कृष्णः कलियुगे भवान्। वैवर्ण्यमभिधत्से त्वं प्राप्तेषु युगसन्धिषु। वैवर्ण्यं सर्वधर्माणाम् उत्पादयसि वेदवित्। वासि वासि प्रतपसि त्वं च पासि विशेष्टसे। क्रुद्धासि शान्तिमायासि त्वं दीपयसि वर्षसि। त्वं हास्यसि न निर्यासि निर्वापयसि जाग्रसि। निःशेषयसि भूतानि कालो भूत्वा युगक्षये। शेषमात्मानमालोक्य विशेषयसि त्वं पुनः। युगान्ताग्रवलीडेषु सर्वभूतेषु किञ्चन। यातेषु शेषो भवसि तस्मात् श्रेयोऽसि कीर्तितः। च्यवनोत्पत्तियुक्तेषु ब्रह्मेन्द्रवरुणादिषु। यस्मान्नच्यवसे स्थानात् तस्मात् सङ्कीर्त्यसेच्युतः। ब्रह्माणामिन्द्रं च यमं रुद्रं वर्णमेव च। निगृह्य हरसे यस्मात् तस्माद्वरिह्योच्यसे। सन्तानयसि भूतानि वपुषा यशसा श्रिया। परेण वपुषा देव तस्माच्चासि सनातनः। यस्मात् ब्रह्मादयो देवा मुनयश्चोग्रतेजसः। न तेऽन्तं त्वधिगच्छति तेनानन्तस्वम् उच्यसे। न श्रीयसे न क्षरसे कल्पकोटिशतैरपि। तस्मात् त्वं क्षरत्वाद्य अक्षरश्च प्रकीर्तितः। विष्टद्वं यत्त्वया सर्वं जगत्स्थावरजङ्गमं। जगदिष्टम्नाश्चैव विष्णुरेवेति कीर्त्यसे। विष्टभ्यतिष्ठसे नित्यं त्रैलोक्यं सचराचरं। यक्षगन्धर्वनगरं सुमहूद्भूतपन्नगं। व्याप्तं त्वयैव विशता त्रैलोक्यं सचराचरं। तस्मात् विष्णुरिति प्रोक्तः स्वयमेव स्वयंभुवा। नारा इत्युच्यते ह्यापो
ऋषिभिस्तत्त्वदर्शिभिः अयनं तस्य ताः पूर्वं तेन नारायणः स्मृतः युगे युगे प्रणष्टां गां विष्णो विन्दसि तत्त्वतः गोविन्देति ततो नाम्ना प्रोचसे ऋषिभिस्तथा ऋषिकानीन्द्रयान्याहुस्तत्त्वज्ञानविशारदाः ईशिता च त्वमेतेषां ऋषिकेशस्ततोच्यसे वसन्ति त्वयि भूतानि ब्रह्मादीनि युगक्षये त्वं वा वससि भूतेषु वासुदेवस्ततोच्यसे सङ्कर्षयसि भूतानि कल्पे कल्पे पुनः पुनः ततः सङ्कर्षणः प्रोक्तस्त्वज्ञानविशारदैः प्रतिव्यूहेन तिष्ठन्ति सदेवासुरराक्षसाः प्रविद्युः सर्वधर्माणां प्रद्युम्नस्तेन चोचसे निरोधा विद्यते यस्मान्न ते भूतेषु कञ्चन अनिरुद्धस्ततः प्रोक्तः पूर्वमेव महर्षिभिः यत्त्वया धार्यते विश्वं त्वया संह्यते जगत् त्वं धारयसि भूतानि भुवनं त्वं बिभर्षि च यत्त्वया धार्यते किञ्चित् तेजसा च बलेन च मया हि धार्यते पश्चान्नादृतं धारये त्वया न हि तद्विद्यते भूतं त्वया यन्नात्र धार्यते त्वमेव कुरुषे देव नारायण युगे युगे मम भारावतरणं जगतो हितकाम्यया तवैव तेजसाक्रान्तं रसातलतलं गतां त्रायस्व मां सुरश्रेष्ठ त्वामेव शरणं गतां दानवैः पीड्यमानाहं राक्षसैश्च दुरात्मभिः त्वामेव शरणं नित्यमुपयामि सनातनं तावन्मेस्ति भयं देव यावन्न त्वां ककुद्विनं शरणं यामि मनसा शतसोऽप्युपलप्स्यसे उपमानं न ते शक्ताः कर्तुं सेन्द्रादिवौकसः तत्त्वं तमेव तत्त्वत्वेत्सि निरुत्तरमतः परं शौनक उवाच ततः प्रीतः स भगवान् पृथ्यैर्षाढ्यचक्रदृक् काममस्या यथा काममभिपूरितवान् हरिः अब्रवीद्य महादेवी माध्यवीयं स्तवोत्तमं धारयिष्यति यो मर्त्यो नास्ति तस्य पराभवः लोकान् निष्कलमशांश्चैव वैष्णवान् प्रतिपत्स्यते एतदाश्चर्य सर्वस्वं माधवीयं स्तवोत्तमम् अधीतवेदः पुरुषो मुनिः प्रीतमना भवेत् इति श्री माधवीयस्तोत्रं समाप्तम्।